ईश्वर परम विष्णु सचिदानंद विग्रह विशेषशोभम् गोविन्दमादिपुरुषं तमहं भजामि आलोकचन्द्रकलसर्पनमानवंशी रत्नाङ्गदं प्रणयकेलिकलाभिलासं श्यामं त्रिभङ्गललितं नियतप्रकाशम् गोविन्दमादिपुरुषं तमहं भजामि अङ्गानिरस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति कान्तितनयन्ति चिरं जगन्ति आनन्दचिन्मयसरुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च देवेषु दुर्लभमादिपुरुषं तमहं भजामि पन्थास्तुतोऽतिशतवत्सरसम्भ्रगम्यो वायोरथापि मनसो मुनिपुङ्गवानां सोऽप्यस्तिरत्प्रपदसिन्यविचिन्त्यकर्ते गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्ड